नमस्ते अस्तु महामाये, श्रीपेटे सुरपूजिते शङ्खचक्रागदाहस्ते महालक्ष्मी नमोस्तुते, नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापा देवी, महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा मूर्ते महालक्ष्मी नमोस्तुते, ते अद्यन्तरहिते देवि आदिशक्तिमहेश्वरी योगजे योगशम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदये महापापा हरिदेवी महालक्ष्मी नमोस्तु ते महा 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 पद्मासनास्ति नमोस्त ते, ते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोस्तु ते महालक्ष्मी अष्टकं विननं द्वारा మన ఇంట్లో ఉన్న దారిద్ర్యమంతా పోయి సంతానం ఆరోగ్యం ఐశ్వర్యం అన్నీ కలుగుతాయి వీడియో ఇష్టమైతే ప్లీజ్ లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్స్ ఫర్ వాచింగ్